वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां च कृते स्वागतं सुस्वागतं च विनिवेदयामि। इदं त्रयोदशपत्रं पाठ्यग्रन्थः भवति लघुशब्देन्दुशेखरः। लघुशब्देन्दुशेखरग्रन्थस्य कारकप्रकरणस्य सूत्रद्वयम् आधृत्य विचारः क्रियते। उभयप्राप्तौ कर्मणि न लोकाव्ययनिष्ठार्थतृणाम् इति सूत्रं द्वयम् आश्रित्य विचारः प्रचलति। पाठ्यस्य मुख्यांशाः इवं भवन्ति। सूत्रार्थः सूत्रे प्राप्तिपद उपात्तस्य प्रयोजनं शब्दानुशासनम् इति प्रयोग उपपत्ति प्रदर्शनं न लोकाव्ययनिष्ठा सूत्रस्य अर्थप्रतिपादनं छात्रस्य हसितम् इति प्रयोगस्य साधुत्व विधानं सूत्रस्य उदाहरणानि। आदौ उभयप्राप्तौ कर्मणि इति सूत्रस्य विचारः क्रियते। उपक्रमः कर्तृकर्मणः कृते इति सूत्रेण कृज्योगे कर्तरि कर्मणि च षष्ठी विधीयते। यत्र वाक्ये कर्तृवाचकं कर्मवाचकं पदं युगपत् प्रयुज्यते तत्र कुत्र षष्ठी भविष्यति इति प्रश्नः उदेति। तत्र कर्तरि षष्ठी स्यात् अथवा कर्मणि षष्ठी स्यात् अथवा कर्तरि कर्मणि च उभयत्र षष्ठी स्यात् इति जिज्ञासा जायते। अतएव उभयप्राप्तौ कर्मणि इति सूत्रं प्रणीतं पाणिनिना। कर्तृकर्मणोः कृते इति पूर्वसूत्रेण सिद्धे नियमार्थम् इदम् आरभ्यते। यत्र वाक्ये केवलस्य कर्तुः प्रयोगः तत्र उभयप्राप्तौ कर्मणि इति सूत्रं न प्रवर्तते। अनेन सूत्रेण कर्मणि एव षष्ठी न तु कर्तरि इति नियम्यते। यत्र विपरीत नियमस्तु न भवति। यतः उभयप्राप्तावेव कर्मणि इति विपरीत नियम स्वीकारे पूर्वसूत्रे कर्म ग्रहणम् अनर्थकं स्यात्। नियमफलं तु कर्तरि षष्ठी प्रतिषेध रूपमेव न तु कर्मणि षष्ठी विधान रूपम्। अन्य निवृत्ति फलिका हि परिसंख्या व्याकरण शास्त्रे नियमपदेन गृह्यते न तु नियमः पाक्षिके सति। उक्तं च विधिः अत्यन्तम् अप्राप्तौ नियमः पाक्षिके सति तथा च अन्यत्र च प्राप्तौ परिसंख्या इति गीयते। अधुना सूत्रार्थः विविच्यते। नियमसूत्रम् इदं कर्तृकर्मणोः कृते इति सूत्रात् कृतिपदम् अनुवर्तते। तेन बहुब्रीहि समासे अन्य पदार्थो लभ्यते। उभय शब्देन कर्तृकर्मणि संबध्येते। उभयोः कर्तृकर्मणोः प्राप्तिः यस्मिन् कृति कृदन्त तदादौ सह उभय प्राप्तिः तस्मिन् उभय प्राप्तौ इति। अत्र सूत्रे पदद्वयम् अस्ति। उभयम् अपि सप्तम्यन्तं पदं तथा च उभयोः प्राप्तिः यस्मिन् कृति तत्र कर्मणि एव षष्ठी स्यात् इति सूत्रार्थः प्रतिपादितः दीक्षितेन। अधुना सूत्रस्य उदाहरणम्
सूत्रस्य उदाहरणम्। दुः धातोः भावे घञ प्रत्यये दोः इति रूपं निष्पन्नम्। अत्र वाक्ये दोः इति पदे भावस्य उक्तत्वम् अस्ति। कर्तुः कर्मणश्च अनुक्तत्वम् अस्ति। दोहन क्रियायाः कर्ता भवति अगोप, कर्म भवति गौः। अतः कर्तृकर्मणोः कृति इति सूत्रेण कर्तृवाचकात् अगोपशब्दात् कर्मवाचकात् च गोशब्दात् युगपत् षष्ठी प्राप्ता। परंतु उभय प्राप्तौ कर्मणि इति सूत्रेण कर्मणि एव षष्ठी इति नियम्यते। एवं च कर्तृवाचकात् च अगोपशब्दात् षष्ठी व्यावर्तते। अतः गोशब्दात् षष्ठी बहुवचने गवामिति रूपं निष्पन्नम्। एवं च कर्तृकरणयोः तृतीया इति सूत्रेण अनुक्ते कर्तरि अगोपशब्दे तृतीया विभक्तौ अगोपेन इति रूपं सिद्ध्यति। अगोपकर्तृकः गोकर्मकः यः दोः स अद्भुत इति वाक्यार्थः। एक निमित्तकत्वे उभय प्राप्तौ कर्मणि इति सूत्रस्य प्रवृत्तिः इति विषये विचारः क्रियते। उभय प्राप्तौ कर्मणि इति सूत्र निष्पन्नो नियमः एककृत प्रकृत्यर्थ क्रिया निरूपिते अनुक्ते कर्तरि कर्मणि च प्रवर्तते। अतः ओदनस्य पाकः ब्राह्मणानां च प्रादुर्भावः इति वाक्ये उभय प्राप्तौ कर्मणि इति सूत्रस्य प्रवृत्तिर्न भवति। यतः अत्र पाकः प्रादुर्भावश्च इति पृथक् कृदन्तपदम्। पृथक् पृथक् कृत प्रकृत्यर्थ क्रिया निरूपिता उदनानिष्ठा कर्मता ब्राह्मणनिष्ठा च कर्तृता वर्तते। अर्थात एक क्रिया निरूपितस्य कर्तरि कर्मणि च यत्र षष्ट्याः प्राप्तिः तत्रैव उभय प्राप्तौ कर्मणि इति सूत्र सिद्ध नियमस्य प्रवृत्तिर्भवति। सूत्रे प्राप्तिपद उपातस्य प्रयोजनं विविच्यते। उभय प्राप्तौ कर्मणि इति सूत्रे प्राप्तिपद उपदेश सामर्थ्यात् यत्र वाक्ये कर्तृकारकं कर्मकारकं च पदं युगपत् प्रयुज्यते तत्रैव उभय प्राप्तौ कर्मणि इति सूत्रेण कर्मणि एव षष्ठी इति नियम्यते। सूत्रे प्राप्तिपदस्य अभावे उभयोः कर्मणि इति सूत्रं भविष्यति। अर्थात सूत्रस्य स्वरूपम् उभय प्राप्तौ कर्मणि इति सूत्रस्य स्थाने उभयोः कर्मणि इति सूत्र स्वरूपं भविष्यति। एवं च यस्याः क्रियायाः कर्ता कर्म च संभवतः तत्रैव षष्ठी स्यात्। तथा च विवक्षित कर्मस्थले अविवक्षित कर्मस्थलेपि अस्य सूत्रस्य प्रवृत्तिर्भवेत्। यतः उभयत्र कर्मणः संभावना विद्यते। यत्र अविवक्षित कर्मतया कर्मान्वयस्य योग्यता नास्ति तत्रापि उभय प्राप्तौ कर्मणि इति सूत्रं प्रवर्तेत। यथा चैत्रस्य पाकः इत्यादौ। अत्रापि उभयोः कर्मणि एव षष्ठी इत्यस्य नियमस्य प्रवृत्तौ कर्तरि षष्ठी न स्यात्। अतः प्राप्तिपदम् आवश्यकम्। प्राप्तिपद उपदेश सामर्थ्य
स्यात् शब्दाधिक्यात् अर्थाधिक्यम् इति नियमेन यत्र वाक्ये कर्तृवाचक कर्मवाचक पदयोः प्रयोगः तत्रैव उभय प्राप्तौ कर्मणि इति सूत्रेण कर्मणि एव षष्ठी भवति। शब्दानुशासनम् इति प्रयोग उपपत्ति प्रदर्शनम् सूत्रे प्राप्तिपद ग्रहणात् एव शब्दानुशासनम् इति प्रयोगस्य उपपत्ति संभवति। शब्दानाम् शब्दानुशासनम् पतंजलिना महाभाष्ये आदौ अथ शब्दानुशासनम् इति वाक्यं प्रयुक्तं तत्र शब्दानाम् अनुशासनम् इत्यत्र उभय प्राप्तौ कर्मणि सूत्रस्य प्रवृत्तिर्न भवति। यतोहि यत्र कर्तृकारकं कर्मकारकं च युगपत् प्रयुज्यते तत्रैव अयं नियमः प्रवर्तते। अर्थात तत्रैव उभय प्राप्तौ कर्मणि इति सूत्रस्य प्रवृत्तिर्भवेत्। अत्र वाक्ये अनुशासनम् इति कृदन्तपदम् ल्युट् प्रत्ययान्तं पदम्, शब्दानाम् इति कर्मवाचकं पदम्, आचार्य कर्तृकम् इति पदम् अत्र वाक्ये न श्रूयते। अतः उभय प्राप्तौ कर्मणि इति सूत्रेण अत्र षष्ठी न प्राप्ता, परन्तु कर्तृकर्मणोः कृते इति सूत्रेण शब्दानाम् इत्यत्र षष्ठी विहिता। एवं च समासे शब्दानाम् अनुशासनम् इति प्रयोगः सिद्ध्यति। यदि उभय प्राप्तौ कर्मणि इति सूत्रेण षष्ठी स्यात् तदा कर्मणि शब्दम् उच्चार्य विहिता षष्ठी न समस्यते इति अर्थकेन कर्मणि च इति सूत्रेण समासस्य निषेधः स्यात्। यदि समासः न स्यात् तर्हि शब्दानुशासनम् इति प्रयोगः असिद्धः स्यात्। स्त्री प्रत्ययोः अककारयोः नायं नियमः इति वार्तिककारेण उक्तम्। स्त्रियां किन् इति अधिकारे विहितयोः अककारयोः प्रयोगे कर्मणि एव षष्ठी न तु कर्तरि इति यः नियमः उक्तः स नियमः न प्रवर्तते। अर्थात उभय प्राप्तौ कर्मणि इति सूत्रं न प्रवर्तते, किन्तु कर्तरि अपि षष्ठी प्रवर्तते, षष्ठी विधीयते। उदाहरणं यथा भेदिका विविच्छा वा रुद्रस्य जगतः इति भेदनं भेदिका पर्याय अरहण उत्पत्तिषु इति सूत्रेण णबुच् प्रत्ययः, जुबरनाकौ इति सूत्रेण बु इत्यस्य अकादेशे, स्त्रीत्वे द्योत्ये अजाद्यतः टाप् इति सूत्रेण टप् प्रत्यये प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्य सुपः इति सूत्रेण अकारस्य इकारादेशे भेदिका इति रूपं सिद्धम्। अथवा धात्वर्थ निर्देशणवुल् वक्तव्यः इति वार्तिकेन अणवुल् प्रत्ययः रुद्र कर्तृक जगत कर्मक भेतुम इच्छा इति अर्थः। अत्र कर्ता रुद्रः, कर्मपदं भवति जगत्, कर्तृकर्मणोः कृते इति सूत्रेण कर्तरि कर्मणि च उभयत्र षष्ठी प्राप्ता, परन्तु उभय प्राप्तौ कर्मणि इति सूत्रेण कर्मणि एव षष्ठी इति नियमः कृतः। तेन रुद्रे कर्तरि जगति कर्मणि च उभयत्र उगपत् षष्ठी विधीयते। तथा च
भेदिका रुद्रस्य जगतः विविच्छा रुद्रस्य जगतः इति वाक्यद्वयं साधु। केचित् अविशेषेण विभाषाम् इच्छन्ति। शेषे विभाषा इति वार्तिकं वर्तते। अकाराभ्याम् अन्यस्मिन् विकल्पेन षष्ठी विधीयते। कर्तरि षष्ठी निषेध रूपस्य उभय प्राप्तौ इति सूत्रस्य तत्रैव कर्तरि षष्ठी संपादकं स्त्री प्रत्ययोः इति वार्तिकं प्राक् वर्तते। अतः कर्तरि एव विभाषा अनेन शेषवचनेन क्रियते। उदाहरणं यथा विचित्रा जगतः कृतिः हरेः हरिणा वा। अत्र हरिशब्दात् विकल्पेन षष्ठी विहिता। पक्षे कर्तृकर्णयोः तृतीया इति सूत्रेण अनुक्ते कर्तरि तृतीया भवति। स्त्री प्रत्ययान्त योगे एव इदं वार्तिकं प्रवर्तते इति कस्यचित् मतम्। अकार भिन्ने कृन्वात्रे इदं प्रवर्तते इति अपरं मतम्। अतः केचित् विशेषेण विभाषाम् इच्छन्ति इति दीक्षितेन उक्तम्। अतः शब्दानाम् अनुशासनम् आचार्येण आचार्यस्य वा इत्यत्र कर्तृवाचकात् आचार्य शब्दात् विकल्पेन षष्ठी भवति। षष्ठी अभाव पक्षे अनुक्ते कर्तरि तृतीया इति तृतीया भवति। अनुशिष्यन्ते असाधु शब्देभ्यो विविच्य बोध्यन्ते येन इति विग्रहे करणे अर्थे लुट् प्रत्यये अनुशासनम् इति पदं निष्पन्नम्। अत्र स्त्रियाम् अधिकार अतिरिक्ते अकार प्रत्यय भिन्ने ल्युट् प्रत्ययान्त कृदन्त पद योगे शेषे विभाषा इति वार्तिकेन कर्तरि विकल्पेन षष्ठी विधीयते। इत्थम् उभय प्राप्तौ कर्मणि इति सूत्रं व्याख्यातम्। अधुना पाठ्यांश संग्रह उपस्थाप्यते। उभय प्राप्तौ कर्मणि इति नियमसूत्रम्। उभयोः प्राप्तिः यस्मिन् कृति इति बहुब्रीहि समासः। अनेन सूत्रेण कर्मणि एव षष्ठी न कर्तरि इति नियम्यते। यत्र एक क्रिया निरूपितस्य कर्तरि कर्मणि च षष्ठी तत्रैव सूत्रमिदं प्रवर्तते। अतः ओदनस्य पाकः ब्राह्मणानां च प्रादुर्भावः इत्यत्र उभयत्र षष्ठी सिद्ध्यति। सूत्रे प्राप्तिपदग्रहणात् चैत्रस्य पाकः इत्यादौ कर्तरि षष्ठी सिद्ध्यति। यत्र कर्मकारकं कर्तृकारकं च जुगपत् प्रयुज्येते तत्रैव कर्मणि षष्ठी इति नियम्यते। नेक्स्ट शब्दानुशासनम् इत्यत्र उभय प्राप्तौ कर्मणि इति सूत्रेण षष्ठी न भवति, किन्तु कर्तृकर्मणः कृति इति सूत्रेण षष्ठी भवति। अतः शब्दानाम् अनुशासनम् इत्यत्र कर्मणि च इति सूत्रेण समासस्य निषेधो न भवति। स्त्रियाङ्किन् इत्यधिकारे विहितयोः अककारयोः प्रयोगे कर्मणि एव षष्ठी इति नियमो न प्रवर्तते। कर्तरि अपि षष्ठी भवत्येव। अकाराभ्याम् अन्यस्मिन् अपि विकल्पेन कर्तरि षष्ठी भवति। केचित् अविशेषेण विभाषाम् इच्छन्ति। तदनन्तरं यत् द्वितीयं सूत्रं न लोकाव्ययनिष्ठा खलर्थतॄणां तद्विषये आलोच्यते। आदौ उपक्रमः प्रस्तूयते। कर्तृकर्मणोः कृति इति सूत्रेण कृज्योगे
कर्तरि कर्मणि च षष्ठी विधीयते। अत्र सूत्रे शेषपदस्य संबंधो न वर्तते। अतः कर्तृकर्मणोः कृति इति सूत्रेण विधीयमाना षष्ठी कृज्योगलक्षणा षष्ठी इति उच्यते। व्यवह्रूपणोः समर्थयोः इत्यादि सूत्रेषु शेषपदं संबध्यते। अतः कर्मणः शेषत्व विवक्षायां षष्ठी विभक्ति ही विधीयते। इत्थं कर्म षष्ठ्याः भेदद्वयं वर्तते। कृज्योग लक्षणा षष्ठी अर्थात शुद्ध कर्तरि शुद्ध कर्मणि विधीयमाना षष्ठी। अपरम भवति कर्म शेषत्व विवक्षा षष्ठी अर्थात कर्मणः शेषत्वेन विवक्षायां विधीयमाना जा षष्ठी। षष्ठी विभक्ति निषेधार्थम न लोकाव्ययनिष्ठा खलर्थतॄणाम् इति सूत्रं प्रणीतं पाणिनिना। परंतु कर्तृकर्मणः कृति इति सूत्रेण या षष्ठी विधीयते तस्याः षष्ठ्याः एव निषेधः न लोकाव्ययनिष्ठा खलर्थतॄणाम् इति सूत्रेण क्रियते। अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति परिभाषया समीपस्थस्य विधेः निषेधो भवति। अतः कृज्योगलक्षणा षष्ठी प्रतिषिध्यते। शेषषष्ठ्याः प्रतिषेधो अनेन सूत्रेण न भवति। अधुना सूत्रार्थः विवेच्यते। कारक षष्ठी निषेधकं सूत्रमिदं खलः अर्थः खलर्थः खलर्थः इव अर्थो येषां ते खलर्थः तत्पुरुष गर्भ बहुव्रीहि समासः लश्च ऊश्च उकश्च अव्ययं च निष्ठा च खडर्थश्च तृञ्च तेषाम् इतरेतर योग द्वंद्व समासे लोकाव्यय निष्ठ खलर्थ तृण तेषाम् लोकाव्यय निष्ठा खलर्थ तृणाम् इति नेति अव्यय पदम षष्ठी शेषे इति सूत्रात् षष्ठी पदम अनुवर्तते। येषां प्रयोगे अनुक्ते कर्तरि कर्मणि च षष्ठी न स्यात् इति सूत्रार्थः संपद्यते। लपदेन कस्य ग्रहणम् इति शंका गच्छति। न लोकाव्ययनिष्ठा इति सूत्रेण लपदं वर्तते। अत्र कस्य ग्रहणम् इति विषय विचारः उपस्थाप्यते। लडादि लकाराणां सामान्येन लपदेन ग्रहणं बुद्ध्यं तेषां लकाराणां साक्षात् प्रयोग न संभवति। यतः लपदं लादेश परम इति दीक्षितेन प्रतिपादितम्। अर्थात लादेशे लत्वस्य सत्यतावच्छेदक धर्मस्य आरोप बुद्ध्य लादेशौ शत्रुशानचौ भवता। नागेशमते तु लपदेन किं गृह्यते लकार संबंधिनः इत्यर्थः। ल संबंध्यर्थ स्वीकारे ददीर्घः इति प्रयोगः सिद्ध्यति। अर्थात कृदन्तस्य दधिः शब्दस्य योगे अनुक्तस्य गोकर्मणः कर्तृकर्मणः कृति इति सूत्रेण प्राप्तायाः षष्ठ्याः न लोकाव्ययनिष्ठा सूत्रेण निषेधो भवति। एवं च ददीर्घाः इति प्रयोगः उपपद्यते। सूत्रस्य उदाहरणानि प्रस्तूयन्ते अधुना। लस्य उदाहरणं भवति कुर्वन् कुर्वाणो वा सृष्टिं हरिः। कुर्वन् इति सत्रि प्रत्ययान्तं कुर्वाण इति सानच प्रत्ययान्तं पदम्। लटः शत्रुशानचौ इति सूत्रेण
लकार स्थानिकौ सत्रिशानचौ आदेशौ प्रत्यय ग्रहण परिभाषया तदंत तदादेह ग्रहणं भवति। अतः कर्तृ कर्मणोः कृतेति सूत्रेण सृष्टि शब्दात् प्राप्ता षष्ठी अनेन सूत्रेण निषिध्यते। अतः सृष्टिम् इति द्वितीया भवति। उप्रत्ययान्तस्य उदाहरणं हरिं दिदृक्षुः द्रष्टुम् इच्छति इति दिदृक्षते, दिदृक्षते इति दिदृक्षुः सनासंसभिक्षुः इति सूत्रेण उप्रत्यये दिदृक्षुः इति रूपं निष्पन्नम्। अत्र उकारेण प्रत्ययग्रहण परिभाषया तदंत विधौ उकारांत प्रत्ययः इति अर्थः। एवं च व्यपदेशिवत भावेन उकारस्यापि ग्रहणं भवति। अतः हरिं दिदृक्षुः इत्यत्र उप्रत्यय प्रयोगेपि हरिशब्दात् षष्ठी निषिध्यते। हरिम् इति द्वितीया विभक्ति। उकारांत प्रत्ययस्य उदाहरणं हरिम् अलङ्करिष्णुः। अत्र इष्णुच् प्रत्ययस्यापि उकारांत तदादि शब्देन ग्रहणात् हरिशब्दात् षष्ठी न भवति। उक इत्यस्य उदाहरणं दैत्यान् घातुको हरिः। हन्ति इति विग्रहे लस पत पद इत्यादिना सूत्रेण उकय प्रत्यये घातुकः इति रूपं सिद्ध्यति। अत्र उक प्रत्ययान्तस्य घातुक शब्दस्य प्रयोगे दैत्य शब्दात् न षष्ठी किन्तु द्वितीया एव। अतएव दैत्यान् घातुको हरिः इति प्रयोगः सिद्धः। कमे हे अनिषेधः। कम धातु प्रयोगे उक प्रत्ययान्तस्य योगे षष्ठी विभक्तेः निषेधो न भवति। षष्ठी निषेध निषेधकम् इदं वचनम्। अतः लक्ष्म्याः कामुको हरिः इत्यत्र लक्ष्मी शब्दात् षष्ठी भवति। अव्ययस्य उदाहरणं जगत् सृष्ट्वा इति। सृज धातोः भावे अर्थे क्व प्रत्यये सृष्ट्वा इति पदं निष्पन्नम्। क्व प्रत्ययान्तत्वात् कृण्वेजन्तः इति अव्ययसंज्ञकम्। अतः कृद् अव्ययस्य योगे जगत् शब्दात् षष्ठी न भवति किन्तु अन्य अव्ययस्य योगे षष्ठी भवत्येव। यथा गृहस्य उपरि। उपरि इति अव्ययपदम्। अत्र अव्ययपदस्य योगे गृहस्य इत्यत्र षष्ठी भवति। केवलं कृद् अव्ययस्य योगे अनेन सूत्रेण षष्ठी निषिध्यते। यतोहि कर्तृकर्मणः कृते इति सूत्रात् कृतिपदस्य अनुवर्तनं भवति। अतएव कृद् अव्ययस्य योगे एव षष्ठी निषिध्यते। निष्ठा प्रत्ययस्य उदाहरणं विष्णुना हता दैत्याः। हता इत्यत्र भूते कर्मणि हक्त प्रत्ययः। निष्ठा प्रत्ययान्त पदस्य प्रयोगात् न षष्ठी। विष्णुना इत्यत्र कर्तुः अनुक्तत्वात् तृतीया विभक्तिः विधीयते। दैत्यान् हतवान् विष्णु इत्यत्र भूते कर्तरि तवतु प्रत्ययः। अतएव हतवान् इति शब्दस्य प्रयोगे दैत्यान् इत्यत्र द्वितीया विभक्ति भवति। विष्णु इत्यत्र प्रथमा विभक्ति भवति। यतोहि तवतु प्रत्ययेन कर्तुः उक्तत्वम् अस्ति। अतएव उक्ते कर्तरि प्रथमा अनुक्ते कर्मणि द्वितीया किन्तु षष्ठी न भवति। खलर्थस्य उदाहरणं
ईषत्करः प्रपंचो हरिणा। ईषत्करः इत्यत्र ईषदुषु इति कर्मणि खल प्रत्यय, अतः हरि शब्दात् षष्ठी न भवति। अनुक्ते कर्तरि तृतीया भवति। तृन् इत्यस्य उदाहरणं त्रिन्पदेन प्रत्याहारस्य ग्रहणं भवति। सत्रि प्रत्यय घटक तृ शब्दात् आरभ्य तृन् इति सूत्र घटक नकारं यावत् ग्रहणं भवति। त्रेन् इति कथनेन तृन् सूत्र अनंतर पठित प्रत्ययस्य ग्रहणं न भवति। शत्रु पूर्वांत प्रत्ययानाम अपि ग्रहणं न भवति। अतः सोमं पवमानः इत्यत्र सानन् प्रत्ययत्वात् सोमम् इत्यत्र न षष्ठी। आत्मानं मण्ड्यमानः इत्यत्र सानच् प्रत्ययत्वात् आत्मशब्दात् न षष्ठी। वेदम् अधीयन् इत्यत्र शत्रु प्रत्ययो भवति। कर्ता लोकान् इत्यत्र तृन् प्रत्ययः, अतः वेद शब्दात् लोक शब्दात् च न षष्ठी। छात्रस्य हसितम् इति प्रयोगस्य साधुत्वं विधीयते अधुना। यथा कृदन्तस्य योगे प्राप्त षष्ट्याः निषेधकं सूत्रं न लोकाव्ययनिष्ठा खलर्थ तृणाम् इति, तस्य निषेधकं वार्तिकं कमेः अनिषेधः इति। तथैव नपुंसके भावेयक तस्य योगे षष्ट्या उपसंख्यानम् इति वार्तिकं न लोकाव्ययनिष्ठा इति सूत्रस्य अपवादभूतम्। अतः छात्रस्य हसितम् इति प्रयोगः उपपद्यते। हस धातोः भावेयक्त प्रत्यये नपुंसकलिंगे हसितम् इति पदं निष्पन्नम्। अत्र कर्तृकर्मणः कृति इति सूत्रेण अनुक्ते कर्तरि षष्ठी प्राप्ता, परन्तु न लोकाव्ययनिष्ठा खलर्थ तृणाम् इति सूत्रेण एव षष्ठी निषिध्यते। नपुंसके भावे अक्तस्य योगे षष्ट्या उपसंख्यानम् इति वार्तिकं न लोकाव्यय सूत्रस्य अपवादत्वात् तं बाधित्वा षष्ठी भवति। देशं भ्रान्तमिति प्रयोगस्य उपपत्तिः प्रदर्श्यते। नपुंसके भावेयक्तः इति सूत्रेण विहिते यक्त प्रत्यये एव वार्तिकं प्रवर्तते, किंतु निष्ठा सूत्र विहिते अक्त प्रत्यये वार्तिकस्य अस्य प्रवृत्तिर्न भवति। यतः निष्ठा सूत्रेण विहितस्य अक्त प्रत्ययस्य ज्ञानं लाक्षणिकं भवति। तवतु निष्ठा इति सूत्रेण विहितः निष्ठा प्रत्ययः, निष्ठा प्रत्ययेन अक्त प्रत्ययस्य ग्रहणं भवति, तवतु प्रत्ययस्य च ग्रहणं भवति। अत्र अक्त प्रत्ययस्य ज्ञानं लाक्षणिकम्। नपुंसके भावे अक्त इति सूत्रेण विहितस्य अक्त प्रत्ययस्य ज्ञानं प्रतिपदोक्तम्, अर्थात साक्षात् उक्तम्। लाक्षणिक नाम लक्षणेन ज्ञातम् लाक्षणिकम्। लक्षण प्रतिपदोक्त परिभाषया नपुंसके भाव्यक्तः इति सूत्रेण विहिते अक्त प्रत्यये एव वार्तिकमिदं प्रवर्तते। लक्षण प्रतिपदोक्तयोः प्रतिपदोक्तस्य एव ग्रहणम्। अतएव नपुंसके भाव्यक्त इति सूत्रस्य एव ग्रहणम्। अतः देशं भ्रान्तमिति प्रयोगः उपपद्यते। अत्र भ्रमुधातोः गत्यर्थ अकर्मक इति सूत्रेण अक्त प्रत्यये नपुंसकलिंगे भ्रान्तमिति पदं निष्पन्नम्। अतः
भ्रांतम इति योगे देशम इत्यत्र प्राप्तायाः षष्ट्याः न लोकाव्यय इति सूत्रेण निषिध्यते। भ्रांतम देशम इत्यत्र नपुंसके भाव्यक्तः इति अक्त प्रत्ययः कथम न स्यात् इति शंका। भ्रांतम देशम इति प्रयोगे देशकर्मणः अविवक्षायां भ्रमुधातुः नपुंसके भाव्यक्तः इति सूत्रेण अक्त प्रत्ययस्य विधानं संभवति। अतः नपुंसके भाव्यक्तस्य षष्ट्याः उपसंख्यानम् इति वार्तिकेन देशम् इत्यत्र षष्ठी स्यात् इति शंका आयाति। अत्र समाधानं क्रियते। वस्तुतः अकर्मकेभ्यः धातुभ्यः एव नपुंसके भाव्यक्त प्रत्ययस्य विधानं भवति। कृतपूर्विकटम् इतिवत् अत्र कर्मणः अविवक्षायां भाव्यक्त विधानं न युक्तम्। यतः कृतपूर्वी इति वृत्ति विषये एव भवति। एतत्तु भाष्य प्रयोगात् एव साधु। अन्यत्र कुत्रापि कृतपूर्वी शब्दस्य प्रयोगः न प्रचलति। प्रकृतस्थले अक्त प्रत्ययान्तस्य भ्रान्तमित्यस्य स्वतंत्रतया प्रयोग लोक प्रसिद्धः। अतएव भ्रान्तमित्यत्र अक्त प्रत्यय विधानम् असंगतं भवति। अहेः सृप्तमित्यत्र कथम षष्ठी स्यात् इति शंका। अहेः सृप्तमित्यत्र चलनमात्रार्थकात् सृप धातुः क्तः अधिकरणे च इति सूत्रेण भाव्यक्त प्रत्ययो विधीयते। अतः नपुंसके भाव्यक्तस्य योगे षष्ट्याः उपसंख्यानम् इति वार्तिकं न प्रवर्तते। तथा च न लोकाव्ययनिष्ठा खलर्थतृणाम् इति सूत्रस्य प्रतिषेधोऽपि न स्यात्। अतएव सुप्तम् इत्यत्र न लोका इति सूत्रेण षष्ठी विभक्तेः निषेधः स्यात् इति शंका। अत्र समाधानं क्रियते। वस्तुतः अहेः सृप्तम् इत्यत्र न कृज्योगलक्षणा षष्ठी अपितु कर्तुः शेषत्वेन विवक्षायां षष्ठी भवति। न लोकाव्ययनिष्ठा खलर्थतृणाम् इति सूत्रं कृज्योगलक्षणायाः षष्ट्याः निषेधं करोति, न तु शेषषष्ट्याः। अतः अहेः सृप्तम् इत्यत्र षष्ठी सिद्ध्यति। यथा अहेः सृप्तम् इत्यत्र शेषत्वेन विवक्षायां षष्ठी विधीयते, तथैव छात्रस्य हसितम् इत्यत्रापि शेषत्वेन विवक्षायां षष्ठी विधानं संभवति। अतः नपुंसके भाव्यक्तस्य इति वार्तिक उपदेशः व्यर्थः स्यात्। अतः वार्तिकमिदं व्यर्थीभूय कारक षष्ठी निषेध विषये शेषत्वेन विवक्षा न भवति इति ज्ञाप्यते। परन्तु कटं कुर्वन् ब्राह्मणस्य इति भाष्य प्रयोगात् ध्वन्यते यत् अक्तातिरिक्त स्थले कारक षष्ठी निषेध विषये शेषत्व विवक्षा न। इत्थं न लोकाव्ययनिष्ठा खलर्थतृणाम् इति सूत्रस्य व्याख्यानं सम्पन्नम्। अधुना पाठ्यस्य मुख्यः अंशः उपस्थाप्यते। न लोकाव्ययनिष्ठा इति कारक षष्ठी निषेधकं सूत्रं कर्तृकर्मणोः कृते इति सूत्रेण या षष्ठी विधीयते तस्याः षष्ट्याः एव निषेधः अनेन सूत्रेण क्रियते। सूत्रे लपदेन लादेशाः गृह्यन्ते इति लिखितस्य मतम्। लपदेन
लकार संबंधिनः इति नागेशमतम्। उक प्रत्ययान्तस्य पदस्य प्रयोगे षष्ठी निषिध्यते। कामुक पदस्य प्रयोगे षष्ठी भवत्येव। तृणपदेन प्रत्याहारस्य ग्रहणं भवति। अहेहि श्रुतम् इत्यत्र शेषलक्षणा षष्ठी, अतः न निषेधः। कारक षष्ठी निषेध विषये शेषत्व विवक्षा न भवति इति ज्ञाप्यते।